यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यस्तवै वैदेहि साङ्गपदक्रमोपनिषदे गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। नमो सभाभ्यः। सुविदितमस्ति यद्दिनां 3/8/2020 ईस्वीतः प्रारभ्य कार्यक्रमोऽयम् अद्य पर्यन्तं प्रचलति दोस्ति। अद्य अस्य कार्यक्रमस्य समापन दिवसः अस्ति। अस्मिन् दिवसे पूर्वनिर्धारित कार्यक्रमानुसारेण प्रथमं विश्वबन्धुत्व विषयमधिकृत्य मम भाषणं भविष्यति। तदनन्तरं धन्यवादं ज्ञापनं कृत्वा कार्यक्रमस्य समापनं भविष्यति। मान्याः संपूर्ण विश्वं व्यापारिक दृष्ट्या अन्य दृष्ट्या च एकस्मिन् स्थाने स्थापयितुम् एका विशेष परंपरा प्रवृत्ता अस्ति। संपूर्ण विश्वं एकस्य आपणस्य कृत्यं वस्तु जातमस्ति यस्मिन् संपूर्णस्य विश्वस्य देशः तथा तेषां कंपनीषु एका प्रतिस्पर्धा जाता अस्ति। इयं नूतन प्रणाली वैश्वीकरणं ग्लोबलाइजेशन शब्देन उच्यते। अद्यतन विश्वस्मिन् शब्दोऽयं व्यापक रूपेण व्यवह्रियते। अस्यां परिस्थितौ विषयेऽस्मिन् संस्कृत वाङ्मये वर्णित विचाराणाम् अंतर्निहित भावनानां कथ्यानां च संदर्भे विचारस्य जिज्ञासा उपस्थापिता। सृष्टिः विषये इतिहासकाराणां जीववैज्ञानिकानां च तथा च वेदेषु विभिन्न प्रकाराणां मतं मिलति। वेदेषु कथितमस्ति यत् सृष्टिः ईश्वरेण कृता विद्यते। एकोऽहं बहुश्याम उपनिषद उपर्युक्त कथनेन सिद्धयति यत् ईश्वरः एव सृष्टेरुद्देशेन विभिन्नानां स्वरूपाणां धारयामास। अस्मिन् प्रकारेण सर्वेपि देशीया वा विदेशीया वा एकस्यैव परमात्मनः पुत्रः। तत्र किं कारणं भेद प्रथमम्। यदा भेद दृष्टि प्रवर्तते तदा जगत्मिदं स्वर्गमिव चकास्ति। न तत्र मोहः शोकादेकसरः न च तदा विजुगुप्सा विचिकित्सा वा बाधते। एकत्व बुद्धौ न दुःखाग्निलेशोऽपि क्लेशोऽपि वा च। अतएव यजुर्वेदे ईशोपनिषदोषि च प्रोच्यते यस्तु सर्वाणि भूतान्यात्मन्येवापश्यति सर्वभूतेषु चात्मानं ततो न च विचिकित्सति। यजुर्वेद यस्मिन् सर्वाणि भूतान्यान् तत्मैवाभूत विजानतः तत्र को मोहः क शोकः एकत्वमनुपद्यत। वेदस्य प्रसंगे कथितमस्ति वेदोऽखिलो धर्ममूलं मनुस्मृति इति समुद्घोषयता मनुना समग्रया सापि वेद निर्धेत धर्म रूपेण प्रतिष्ठा विहिता।
मानवस्याखिलं कृतजात्य कर्तव्याकर्तव्यं वा वेदेषु निरूप्यते। अतएव वेदा आचार संहिता रूपेण प्रमाणीक्रियन्ते। यः कश्चिद् धर्मेण मनुना प्रकीर्तितः स सर्वो विहितो वेद सर्वज्ञानमयो हि सः। मनुस्मृति। सर्वेपि विद्वज्जनाः भारतीयाः दार्शनिकाः आचार शिक्षण प्रवणाः स्मृतिकाराः शब्दतत्त्वमीमांसा दक्षाः वैयाकरणाः अन्ये च शास्त्रकाराः वेदानां परं प्रामाण्यं प्रतिपदम् उद्घोषयन्ति। विश्वबन्धुत्वस्योपदेश निखदेपि उपलभ्यते। यस्तु सर्वाणि भूतान्य आत्मनेवाप्नुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते। ईशोपनिषत्। समाजस्य देशस्य राष्ट्रस्य च सर्वविधि समुन्नत्यै विचारसाम्यं मतैक्यं सामञ्जस्यं चाभीष्ट कथितमस्ति। समानी व अकुतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहाति। ऋग्वेद। वेदः संपूर्ण जगत ब्रह्ममयं मन्यते यतो हि उक्तवान् सर्वब्रह्ममयं जगत्। विश्वबन्धुत्वस्य कामना वेदस्य अनेकाः मंत्राः सन्ति। यथा आब्रह्मण ब्रह्मणो ब्रह्मवर्चसी जायताम्। यजुर्वेद। विश्वानि देव सवितु दुरितानि पराशुव यद्भद्र तन्नाशुव भद्रं कर्णेमि शृणुयाम देवा भद्रं पश्येमि। यजुर्वेद ऋग्वेद। उदावहम् एतद् यद् निखिलेऽपि भुवने पाश्चात्या पौरस्त्याश्च विपतिश्चतो भारतीय दर्शनानां मुक्तकण्ठेन एकस्वरेण च महत्त्वं स्वीकुर्वते। भारतीय दर्शनानां महत्त्वविषये न कस्यापि विदुषो विप्रतिपत्ति। भारतीय दर्शनेषु विश्वस्य समाजस्य संस्कृतेश्च समुत्थानस्य महती कामना दृश्यते। दर्शनेषु तथाविधं तत्त्वानां समवायः स्यात् येन वैश्विकी सामाजिकी सांस्कृतिक च समुन्नति संभाव्यते। प्राचीनैर्भारतीय ऋषिभिर्महर्षिभिश्च सततमेवोदीरितं यत् सर्वभूतहित साधन अस्माकं लक्ष्यं। तत्र राष्ट्रदेशाभिभेदो विपज्जनकः एव। यदा स्वार्थबुद्धिर्हीयते तदैव दैवत्वं जागर्ति। अस्माकं सम्पूर्ण जीवन दर्शनं विश्वधर्मे सर्वोदय भावना मूलम् आधत्ते। उच्यते यत् सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्ति मा कश्चित् दुःखभाग् भवेत्। सुभाषितानि। वेदेषु यज्ञ प्रक्रियाया एतद्देव महत्त्वं यत् तत्र स्वार्थ परिहारपूर्वकं परार्थ साधनं शिक्ष्यते। एतद्देव यज्ञ प्रक्रियायां स्वाहा स्व आ हा अर्थात स्वार्थस्य सर्वथा त्यागः इति। इदं नो मम इत्यादिभिः पदैर्निर्दिश्यते। निजत्व परत्व भावना तु अल्पधियामेवाभिमगता। ते ममेदं परकीयम् एतद् इति विभेदम् आश्रयन्ते। परं ज्ञानिनस्तत्त्वदर्शिनश्च समत्वं बुद्धित्वम् आश्रित्य जगतहितचिन्तने सर्वलोक कल्याणे च प्रवर्तन्ते। अतएव साधु उच्यते अयं निजः परो वेति गणना च लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। हितोपदेश। धार्मिक दृष्ट्या संपूर्ण विश्वे सत्यस्य प्राधान्यं स्वीकुर्वन्तु। सत्य सर्वजगन्मूलं
जगदाधारकं परम सत्यानास्ति परं ज्योति धर्मस्य जीवितम कपिलस्य सते कल्याणाय हित सत्यम एत सर्वलोक हित संपादने प्रभवति सर्वस्य च जगतः सुखमावहति समाजस्य च संरक्षणं विदधाति ततः सत्यम यत्र देश कालादि भेदेपि न वैपरीत्यं परिवर्तन क्षत्वं वा तत् सत्यमिति अखिल विश्वे सर्वे धर्मावलंबी मन्यते अधर्मेण धते तावत् ततो भद्राणि पश्यति ततः संपन्नात् जयति समूलस्तु विनश्यति मनुस्मृति असत्याश्रयेण तत्कालिकी अल्पकालिकी वा समुन्नति सुलभा परं सोन्नति ख्यातिर्वा दुखोर्दका दुखान्ता च सत्यता दृश्यैव संपूर्णे विश्वेपि अहिंसायाः महत्त्वं दृश्यते अहिंसायाः जीवनोपयोगित्वम् आश्रित्यैव प्राचीनैः शास्त्रकारैः तस्योपदेयत्वम् उद्घोष्यते यथा अहिंसा सत्यमस्तेय ब्रह्मचर्य संग्रह शरीराश्रम आस्वाद सर्वत्र भयवर्जनम सर्वधर्म समानत्वं स्वदेशी स्पष्ट भावना एकादश सेवायै धर्म तत्वे व्रत निश्चये सर्वोदय सिद्धांत यो हिंसकानि जीवानि हीनस्त्यात्म सुखेच्छया स्वजीवं स्मृतं सेव न कचित् सुख वेदते मनुस्मृति अहिंसैव सगुणो येन विश्वबन्धुत्वं विश्वप्रेमं विश्वहित साधनं च संभाव्यते अहिंसैव धर्ममार्गः अहिंसायाः परिपालनार्थमेव भगवान् बुद्धः भगवान् महावीरः महर्षि दयानन्दः महात्मा गान्धीश्च स्वजीवनं समर्पयामासुः अहिंसा प्रचारे एवैतेषां जीवनं व्यतीताय अहिंसा शास्त्रेणैव महात्मा गांधी पराधीनतापसां संच्छिद्य भारतवर्ष स्वाधीनताम् आलभ्यवत अहिंसाश्रयेणैव महर्षि दयानन्दो विश्वप्रदं ब्राह्मणं जगन्नाथम् अमुञ्चत अहिंसायुक्त विश्वधर्म भावना विष्णु कल्याण मूला त्रिवन्तो विश्वमार्जं ऋग्वेद इति वदतो वेदस्याप्ये तदेत भाविमतं सर्वेषां धर्माणां सारभूत तत्त्वानां संग्रहेण विश्वधर्मत्वं संभवति अतएव पतञ्जलिनां अहिंसा सत्यादि यमानां महत्त्वं वर्णयता प्रोच्यते यत् यमास्ते गुणाः सन्ति ये सर्वधर्मैः स्वीक्रियन्ते एते सार्वभौमाः महाव्रतम् इति व्यपदिशन्ते अहिंसा सत्यास्तेय ब्रह्मचर्य परिग्रहायमा योग दर्शन जाति देश काल समयावनच्छिन्ना सार्वभौमा महाव्रतम योग दर्शन इदानीं विश्वबन्धुत्वस्यावश्यकता सर्वथा वर्तते जगदिदं सुख दुखात्मकं सुखान्तरं दुखं दुखान्तरं सुखं सुख दुखयो परिवृता भुवन में तत् न हि लोके कश्चन दुखम इष्टत्वेन कामयते दुख निरोधस्यैक एवोपायः भुवने शान्ते सद्धर्मस्य च संस्थापना यदि मानवो मानवं स्वबन्धुत्वदृशा निरीक्ष्यते तर्हि परशोषण प्रक्रियैव समाप्येत शोषणस्य मूले स्वार्थ सिद्धि स्वसुखवाप्ति कामना च अस्ति महत्वाकांक्षा च मानवं परशोषणे प्रेरयति यदि परार्थ निष्पादन पूर्वकं स्वसुख साधनम् अभिलषेत तर्हि न पारस्परिक विवादः कलहः संघर्षः परशोषणं च न भविष्यति सुविदित तथ्यमिदं यद दुष्कृतं दुष्कृतं जनयति सुकृतं च सुकृतं अस्माभिः विद्वेषं विरोधं कलहं युद्धं च भावनया परित्यागं कृत्वा स्नेहस्य प्रेम भावनाया सहानुभूति सद्भावस्य ममत्वस्य च आश्रयः करणीयः
यदा अनेन प्रकारेण सामाजिकं राष्ट्रियं अंतरराष्ट्रियं वा कार्यं भवति तदा तस्य सुखदः समृद्धिकारी लोकहितकारी च परिणामः अवश्यमेव भविष्यति। समीक्षोपरांत ज्ञायते यद दुश्चरितं मानवं दानवं विधत्ते। सत्कर्म मानवस्य मानवत्वं पोषयति, परहिताश्रयं विश्वबन्धुत्वं च मानवं दैवत्वं प्रापयति। जीवने दैवत्व प्राप्ति कामना स्यात् चेत् तर्हि वसुधैव कुटुम्बकं व्यवहरणीयं च सर्वदा जगत कल्याणार्थमुद्देश्यम् आचरणं करणीयं। यतो हि दुर्गा सप्तशते कथितमस्ति सर्वमंगल्ये मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते इति। अनन्तरम् अस्य कार्यक्रमस्य समापनम्। मान्या महाविद्यालये नायोत्यस्मिन् कार्यक्रमे पूर्वनिर्धारित विषयानुसारं प्राध्यापकैः स्वस्वविशिष्ट व्याख्यानं प्रस्तुतमस्ति। कार्यक्रमस्य सञ्चालने शिक्षकेतर कर्मचारिणां छात्राणाम् अन्येषां जनानां च पूर्णसहयोगः प्राप्तोऽस्ति, यः प्रशंसनीयोऽस्ति। ये जनाः अस्य कार्यक्रमस्य साफल्ये स्वकीयं योगदानं प्रदत्तवन्तः तान् सर्वान् प्रति महाविद्यालय पक्षतः स्वपक्षतः कृतज्ञता ज्ञापयामि, धन्यवादं च ज्ञापयामि। पूर्णरूपेण अहं विश्वासं करोमि यत् भविष्येऽपि भवताम् उत्कृष्टं सहयोगं प्राप्स्यामि। जयतु संस्कृतं, जयतु भारतम्।